वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ पार्वती परमेश्वरौ। द्वितीय सर्गे अस्माभिः दृष्टं यत् दिलीपः राजा दिलीपः गां सेवितुं वनं प्रति गतवान्। कीदृशं तत्र सेवाम् इत्यादिकं करोति तत्सर्वं प्रदर्शितम्। अधुना गां सा गौः पुनः आश्रमं प्रति अपि आगच्छति सायङ्कालसमये। यदा सा आगच्छति तदा राज्ञः पत्नी सुदक्षिणा पुनः गोः पूजाम् इत्यादिकं सर्वं कृतवान्। ततः अनन्तरं राजा दिलीपः स्वगुरोः पादान् प्रणिपत्य पुनः सायङ्कालसमये भोजनादिकं सन्ध्यादिकं सर्वं कृत्वा गां सेवति। तत्सर्वम् अस्माभिः दृष्टम्। अधुना द्वितीयदिने यथा गौः उत्तिष्ठति तदा राजा अपि उत्तिष्ठति इति एकः श्लोकः। चतुर्विंशतितमः श्लोकः अस्माभिः दृष्टः। दर्शयामि पुनः। अयं सः श्लोकः। अन्वयः अस्य एवं वर्तते। गोप्ता नाम रक्षकः गृहिणी सहाय along with his wife अन्तिकन्यस्त बलिप्रदीपां ताम् अन्वास्य। नाम अन्तिक नाम तत् गोशाला अथवा यत्र गौः तिष्ठति तत् प्रदेशः। तत्र किं स्थापितमासीत्? प्रदीपं प्रदीपः स्थापितः आसीत्। तादृशां तद् भवति विशेषणम् ऑफ दैट काउ। अन्तिकन्यस्त बलिप्रदीपां ताम् अन्वास्य having served her क्रमेण सुप्ताम् अनुसंविशेष। when she was sleeping, that cow was sleeping, he also slept. When she wake up in morning, Raja also wakes up. सुप्तोत्थिताम् अनुदत्तिष्ठत इति दृष्टमासीत् एतत्। सायं दोहावसानात् परं निषण्णायाः धेनोः समीपे उपहाराः दीपाः च स्थापिताः आसन्। सपत्नीकः दिलीपराजः तस्याः समीपे उपाविशत्। तस्यां शयितायां सत्यां सः शयितः। प्रभाते तस्याम् उत्थितायां सत्यां राजा दिलीपः अपि उदतिष्ठत इति अर्थः। अधुना अग्रिमः श्लोकः। इत्थं व्रतं धारयतः प्रजार्थं समं महिष्या महनीयकीर्तेः। सप्तः व्यतीयुः त्रिगुणानि तस्य दिनानि दीनोद्धरणोच्चितस्य। इत्थं in this manner। प्रजार्थम इत्यस्य अर्थः भवति for the sake of प्रजा। महिष्याः समम् अत्र वस्तुतः कारक प्रकरणं यदा अधीतं तत्र सह साकं सार्धं समम् एतैः योगे तृतीया भवति। समम् इत्यस्य अर्थः अपि सह इति भवति। महिष्या समम् नाम किं? महिष्या सह along with महिषी राणी the queen, his wife। व्रतं धारयतः। व्रतं धारयतः नाम किम? of Dilip, one who does व्रतं, one who observes that। and another vishesham is mahaniya kirte। mahaniya kirte of him whose kirti is mahaniya। mahaniya means adorable fame। okay, adorable fame, of adorable fame। दीन उद्धरणोच्चितस्य चित्तस्य। दीन नाम दैन्ययुक्तः पर्सन और पीपल। तेषाम् उद्धरणं यस्य चित्ते भवति तादृशः दीनोद्धरणचित्तस्य।
Dinani vyatiyuhu. He passed few days. How many days? दिनानि व्यतीयुः बहुवचनम् उपयुक्तं किन्तु सप्त त्रिगुणानि तत्र गुणाकारः कर्तव्यः अधुना त्रिगुणानि सप्त दिनानि नाम किं सप्त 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 एकविंशति एकविंशति दिनानि राज्ञा व्यतीतानि नाम लाइक अ मंथ ऑलमोस्ट मंथ एवं इत्थं हाँ 3 weeks. हाँ 3 weeks इत्थम् अनेन प्रकारेण प्रजार्थं संतानाय महिष्या समं नाम अभिषिक्तपत्न्या समं महिषी नाम किं राजा भवति चेदेव तत्र महिषी इति शब्दः सः राजा अस्ति अभिषेकः तस्य जातः इति कृत्वा यदा तस्य अभिषेकः भवति तेन सह राज्ञी या भवति तस्याः अपि अभिषेचनं भवति अभिषिक्तपत्न्या नाम सुदक्षिणा इति महाराणी आसीत् खलु तत्र अन्याः अपि पत्न्यः किन्तु मुख्यपत्नी तु सुदक्षिणा एव अभिषिक्तपत्न्या सह नाम कृताभिषेकां महिषी इति उच्यते महिषी सा एव यस्या अभिषेकः जातः व्रतं धारयतः सरलमस्ति तस्य ट्रान्स्लेशन् न दत्तं महनीया पूज्या कीर्तिः यस्य कीर्तिः महनीया वर्तते बृहती कीर्ति यस्य तादृशः राज्ञः महनीयकीर्तेः दिनानाम् उद्धरणं नाम किं दैन्यविमोचनं दैन्यानां मुक्ति तत्र उचितस्य परिचितस्य एङ्गेज्ड उचितस्य परिचितस्य इति दीनोद्धरणोचितस्य तस्य नृपस्य यः गुणाः आवृत्तयः येषां तानि त्रिगुणानि त्रिवृत्तानि सप्तदिनानि नाम किम् 21 दिनानि व्यतीयुः सरलमासीत् एतत् 21 दिवसाः व्यतीताः अग्रिमः अन्येद्युरात्मानुचरस्य भावं जिज्ञासमाना मुनिहोमधेनुः गङ्गाप्रपातान्तविरूढशष्पं आविवेश प्रविष्टवती का प्रविष्टवती मुनिहोमधेनुः अन्येद्युः अन्यस्मिन् दिवसे अपरस्मिन् दिवसे मुनिहोमधेनुः आविवेश प्रविष्टवती कुत्र प्रविष्टवती व्यतिक्रमेण गच्छामः गह्वरम् आविवेश केव् in the cave she entered कस्य गह्वरम् उच्यते गौरी गुरोः अत्र गुरुशब्देन पिता इति अर्थं स्वीकुर्मः पिता इति अर्थः तस्य गौरी गुरोः गौरी नाम पार्वती तो पार्वती पितुः नाम हिमालयस्य गह्वरम् आविवेश हिमालयः इति अर्थः तत्र कीदृशं गह्वरम् आसीत् तत् गङ्गाप्रपातान्त विरूढशष्पं गङ्गायाः प्रपातेन विरूढानि शष्पाणि यत्र तादृशं गह्वरं नाम यत्र तृणादिकम् अधिकम् अस्ति कस्मात् गङ्गायाः प्रपातः भवति गङ्गायाः when Ganga falls down so because on that water the tender grass was grown up so in that place she entered किंतु for what purpose आत्मानुचरस्य भावं जिज्ञासमाना she wanted to examine whether he is serving with devotion or not so atmanucharasya one who is servant in the sense one who is serving that cow tasya bhavam jidnyasamana one who wants to know the devotion bhava shabdena devotion yatra svikurmah she entered to examine the raja अन्येद्युः
अन्यस्मिन् दिने नाम 21 दिनानि गतानि, अधुना 22 दिने, अन्यद्युः नाम अन्यस्मिन् दिवसे अथवा 22 दिने, सद्यः परोत्परारि इत्यादिना निपातनात् अव्ययम् अन्यद्युः इति अव्ययम् इति उच्यते। अद्य अत्र अह्नाय पूर्वे अह्नात्यादौ पूर्वोत्तरापरात्, तत्र किमपि अमरकोशस्य एक अयं श्लोकः, तथा धरान्यान्यतरेतरात् पूर्वेद्युरादयः इति अपरस्मिन् दिवसः इत्यस्य कृते एते शब्दाः। अद्य अत्र अह्नाय पूर्वे, अह्नात् पूर्वो उत्तरपरात् इत्यादिकं सर्वम् अस्तु। अत्र अन्यद्युः इत्यस्य अपरस्मिन् दिने इति अर्थं स्वीकुर्मः। मुनिहोमधेनुः सरलमस्ति। मुनेः होमस्य कृते या धेनु वर्तते मुनिहोमधेनु, मुनेः होमार्थधेनु, मुनेः होमः षष्ठी तत्पुरुष, होमार्थधेनु चतुर्थी तत्पुरुष समास, या धेनु वर्तते। आत्मानुचरस्य भावं नाम तस्य भावम् अभिप्रायं दृढभक्तित्वं, वस्तुतः दृढभक्तित्वम् इति भवेत्। तज्ज्ञातुं भावः नाम अभिप्रायः, आशयः इति यादवः। जिज्ञासमाना ज्ञातुम् इच्छन्ति सा धेनुः किं कृतवती, गह्वरं प्रविष्टवती, तस्य कृते अग्रे उच्यते। जिज्ञासमाना ज्ञातुम् इच्छति, ज्ञा श्रु स्मृ दृशां सनः इत्यनेन तत्र सन प्रत्ययो कृत्वा शानच् प्रत्ययः विहितः। जिज्ञासमानः, जिज्ञासमाना स्त्रीलिंगी, one who want continuous tense it would be जिज्ञासमाना, one who is willing to know. Okay. Willing to know या wanting to know? जी, willing to know, wanting to know. wanting to know, हाँ करेक्ट। प्रपतति अस्मिन् इति प्रपातः, प्रपात शब्दः उपयुक्तः खलु अत्र। प्रपात, गंगा प्रपात, सुप्रपातः शब्दः कथं निर्मितः, प्रपतति अस्मिन् इति प्रपातः, यत्र जलम् इत्यादिकं पतति तत् प्रपातः, पतनप्रदेशः। गंगायाः प्रपातः, गंगायाः प्रपातः षष्ठी तत्पुरुष। तस्य अन्ते समीपे, अन्ते इत्यस्य अर्थः समीपे, विरूढानि नाम वृद्धानि जातानि शष्पानि, शष्पानि नाम किम्, अत्र नूतनः शब्दः भवत्याः कृते। बालतृणं नाम शष्पं, शष्पं बालतृणं वयं वदामः खलु, तत्र बहु तृणम् अस्ति, किन्तु यदि बालतृणम् अस्ति चेत् तस्य कृते नूतनः शब्दः शष्प इति। शष्पानि बालतृणानि यस्मिन् तत् गंगा प्रपातान्त विरूढ़ शष्पं, शष्पं बालतृणं घासः, घासः इति अपि वस्तुतः संस्कृत शब्द एव इति अमरः। गौरी गुरोः पार्वती पितुः गह्वरं गुहाम् आविवेश। अधुना राजा किं चिन्तयति? शष्प का आई एम सॉरी, शष्प का मतलब टाइप ऑफ ग्रास है। हाँ, इट इज लिटिल ग्रास, ज्यादा ग्रोन अप नहीं है, नया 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 जो उत्पन्न हुआ, फ्रेश ग्रास, फ्रेश ग्रास। शष्प, हाँ शष्प इति वदामः। हाँ जी। साधुष्प्रदर्शा मनसापि हिंस्रैः इत्यदृशो वा प्रहिते क्षणेन अलक्षिताभ्युत्पतनो नृपेण प्रसंह्य सिंहः किल तां चकर्ष। अधुना तत्र सिंहः आगच्छति, तां धेनुं ततः नयति, परीक्षामेव, किन्तु कीदृशमस्ति पश्यामः। अधुना राजा किं चिन्तयति? सा हिंस्रैः मनसापि दुष्प्रदर्शा, कोऽपि हिंस्रः पशुः तां धेनुं न नेष्यति इति तस्य मनसि अधुना भावः वर्तते। Now he is thinking, I am there, I am going to protect her anyway. So, and this place is very, it looks like very quiet, so nobody will attack on cow. That way, thinking that way, what he does,
सा धेनुः हिंस्रैः मनसा अपि दुष्प्रदर्शा। दुष्प्रदर्शा इत्यस्य अर्थः दुःखेन नाम तस्याः किं कः शब्दः अत्र दुष्धर्षा तस्याः किं हरणं क्लिष्टकरं वर्तते तादृशी सा तस्य अर्थः इति चिन्तयित्वा अद्रिशोभा प्रहिते क्षणेन। now what he is doing, he is focusing on Adrishobha. Now he is in the place of Himalaya, right? So he is looking at the beauty of Himalaya. So Adri naam Himalaya. Adrehe shobha prahita ikshanena, one whose ikshanam drishti is on that parvata Himalaya. हिमालय नहीं, हाँ हिमालय, क्षम्यता। अलक्षित अभ्युत्पतनः नास्य अवान्तरः शब्दः कः? अभ्युत्पतनम् आभिमुख्येन उत्पतनम् अलक्षितम् अभ्युत्पतनं यस्य सः। One whose attack was not observed. So that way here is the translation. Alakshita means was not observed. What? Abhyutpatanam, attack. Nrupena simhaha tam prasayya chakarsha kila. Nrupa was not looking at that cow. In that time, simhaha tam prasayya chakarsha, he just attack on her and he was just dragging over, he was लेके जा रहे थे, carrying, dragging, pulling that cow. That is how Kalidasa says. Let's look at the tika. सा नाम धेनुः हिंस्रैः व्याघ्रादिभिः मनसा अपि दुष्प्रदर्शा। दुष्प्रदर्शा इत्यस्य कृते शब्दः इंग्लिश शब्दः कः भवेत्? अनएक्सेसिबल इवन विथ माइंड, दुष्प्रदर्शा इति हेतोः अद्रिशोभा इति भवेत्। अत्र टाइपो वर्तते। अद्रिशोभायां प्रहिते क्षणेन नाम किं? दत्तदृष्टिना नृपेण, नृपस्य विशेषणं नृपेण, कीदृशेन नृपेण? दत्तदृष्टिना नृपेण। कुत्र दृष्टि दत्ता? अद्रिशोभायां दत्तदृष्टिना नृपेण। अलक्षित अभ्युत्पतनम् इत्यस्य अर्थः अभिमुख्येन उत्पतनं यस्य सः सिंहः। अलक्षित अभ्युत्पतनः इति सिंहस्य विशेषणं। तां धेनुं प्रसह्य नाम बलात्कारात्, हठात्, प्रसह्य तु हठार्थकम् इति अमरः। चकर्षः कृष्टवान्, हरणं कृत्वा नीतवान्। किल इति अलिके, निश्चयेन इति अर्थः। तदीयमाक्रन्दितमार्तसाधोः गुहानिबद्ध प्रतिशब्ददीर्घम् रश्मिष्विवादाय नगेन्द्रसक्तां निवर्तयामास नृपस्य दृष्टिम्। अस्य अन्वयं पश्यामः। गुहानिबद्ध प्रतिशब्ददीर्घं तदीयम् आक्रन्दितम् आर्तसाधोः नृपस्य नगेन्द्रसक्तां दृष्टिं रश्मिषु आदाय इव निवर्तयामास। अधुना पुनः उपमा दीयते कालिदासेन। कालिदासः एवं वदति, यथा कश्चन सारथी अश्वान् किम् आहरति, तथैव अयं राजा अपि तस्याः आक्रन्दनं श्रुत्वा स्वस्य दृष्टिं किं कृतवान्? निवर्तयामास, दृष्टिं निवर्तयामास। He just pulled his दृष्टि from that Adrishobha. So that is how shloka goes. गुहानिबद्ध प्रतिशब्द दीर्घम, तस्य अर्थः गुहानिबद्ध
प्रतिशब्द सा अधुना गुहायां प्रविष्टा सिंहेन सह, नाम सिंहेन एव नीता। सा कथं गच्छति, ध्वनिं कुर्वती गच्छति धेनु। नाउ यदा सा गह्वरमध्ये प्रविष्टवती तदा तत्र प्रतिध्वनिः एको तत्र आगच्छति खलु। She was crying and that sound was made double, that which was alonged dirghah due to the echo pratishabda on being confined in the cave. So that is guha nibaddha pratishabda dirgham. तस्याः धेनोः इदं तदीयम्। अयं शब्दः पुनः पुनः यदा वयं भाषणम् इत्यादिकमपि कुर्मः तदा मदीयः नाम मम इदं यत्किमपि दर्शनीयं, मदीयं गृहं, मदीयं वाहनम् इत्यादिकं, तदीयं तस्य इदम् अथवा तस्याः इदं तदीयं, भवदीयं भवदीयम् इति अपि वदामः, भवतः अथवा भवत्याः इदं भवदीयम् इत्यादिकम् अयं शब्दः महत्वपूर्णः, पुनः पुनः उपयोक्तुं शक्यते। आक्रन्दितं किं श्रुतवान् सः, आक्रन्दनम् अथवा आर्तघोषणम् अथवा ध्वनिः, रोदनध्वनिः इति सः श्रुतवान्। आर्तेषु आपन्नेषु साधोः हितकारिणः, one who is in trouble, so one who is a person who solves problems of other is called artha sadhu. Artha nama one who is in sankata. Tasya sadhukari, one who does good for them. So artha sadhoho nama nrupasya dilipasya नगेन्द्र सक्तां दृष्टिं रश्मिषु आदाय इव गृहीत्वा निवर्तयामास। अत्र रश्मिषु आदाय इव इति उपमा। रश्मिषु नाम प्रग्रह, लगाम को क्या बोलते हैं? रेन्स, REINS, रेन्स। अच्छा, ये यहाँ नूज ऑफ रोप्स ऐसा कुछ दिया है। By catching as it were noose of ropes. So Sarathi just takes what? The reins. Pulls the reins of the horse. In the similar way, he just pull his drishti, sight from Himalaya, and now he was focusing on that sound. That's it. रश्मिषु प्रग्रह, प्रग्रह मीन्स नूज, रश्मि किरण, किरण इति अपि अपरः शब्दः अस्य, प्रग्रहः किरण प्रग्रहु रश्मि इति अमरः, आदाय स्वीकृत्य गृहीत्वा निवर्तयामास इति अर्थः। अधुना सपाटलायां गवितस्थिवांसं, सपाटलायां गवितस्थिवांसं धनुर्धरः केसरिणं ददर्श, आदित्यकायामिव धातुमय्यां लोध्रद्रुमं सानुमतः प्रफुल्लम्। अधुना वस्तुतः सः गां पश्यति। कीदृशीं गां पश्यति? सा अधुना अद्रि, अयं श्वेतवर्णीयः अद्रि, तत्र पुनः पाटला काउ वर्तते, गो वर्तते, ततः अपि तस्याः उपरि अयं केसरी वर्तते। श्वेतवर्णः पाटलवर्णः तथा सः केसरयुक्त, केसर कलरयुक्त वर्णयुक्तः तत्र केसरी तस्याम् उपरि अधुना आक्रमणं कृतवान् अस्ति। कीदृशः सः, कीदृशं तद्दृश्यं, तस्मिन् विषये किञ्चित् चिन्त्यते। अत्र उच्यते धनुर्धरः, धनुर्धरः द आर्चर, द राजा, किंग, सः पाटलायां गविं, पाटलायां गवि सप्तमी विभक्ति, तस्यां गवि गो उपरि, गोः उपरि तस्तिवांसं केसरिणं, तस्तिवांसं नाम अस्य कः अर्थः मल्लिनाथः करोति? स्थितम्, ओके, तस्तिवांसं नाम स्थितं, तस्याः उपरि स्थितम् इति अर्थः। केसरिणं, केसरी इत्यस्य सिंहः, सानुमतः, सानुमतः अद्रेः
धातोर्गैरिकस्य विकारोः धातुमय। सानुमत इत्यस्य अर्थः नाम कुत्रचित् पर्वते किं भवति, धातुयुक्तः, दट् कलर् युक्तः कयं प्रदेशः भवति। नाम अद्रिः सर्वदा एव श्वेतः, यतोहि तत्र हिमः भवति, किन्तु कुत्रचित् कस्मिंश्चित् स्थले तत्र अयं हिमः न भवति इति कृत्वा तत्र भिन्नः कलर, यथा मिट्टी कलर जो भी है उससे युक्त धातोः गेरू कलर, जो गेरवा कलर बोलते हैं, वैसा उसका वर्ण है। अभी तस्याम धातुमय्याम अधित्यकायम ऊर्ध्वभूमौ प्रफुल्लम लोद्रद्रुमम इव ददर्श। लोद्रद्रुमम, now I don't know how it looks, but it says, they say that it looks like orange color. It might have orange color. I need to find out how it looks. So as though the tree appears on that mountain which is Shvetavarniya, and in between there is a dhatu gairu color. Upon that there is a lodra druma, lodra vrikshah upon that tekadi. So basically धनुर्धर राजा उस काऊ को देख रहा है, धेनु को देख रहा है, और कैसे वो दृश्य कैसा, basically what happened, दिलीप राजः श्वेत रक्तवर्ण धेनोः, श्वेत तथा रक्त, पृष्ठतः श्वेतवर्णः तथा धेनोः रक्तवर्णः तत्र अस्ति, तस्य उपरि आक्रम्य स्थितं सिंहं पर्वतस्य गैरिकत्वत्याम् ऊर्ध्वभूमौ विकसित लोद्रद्रुमम् इव ददर्श. That is the idea. In English, I will try to explain. Sah Dhanurdharah, that archer, Dadarsha, he saw, Kesarinam, the lion. Kesari, why it is Kesari? It is called Kesari. So those that have mane, M-A-N-E, mane, it's called Kesara. That is called Kesari, one who has that kind of, Kesara. Tastivamsam, that which was seated, where Gavi, on the top of that cow. Patalayama, which kind of cow? On that which is reddish brown or rose petal, rose or patal color, in color. Lodra drumam iva, like a lodra druma. Now English translation I don't think is there. Lodra is a tree, right? So like with orange blossoms, I think. So just like the tree with orange blossoms against the white mountain, similarly you see a lion against that rosy cow, है ना? ये देखना पड़ेगा, इंटरेस्टिंग होगा जरा वृक्ष ये ना. Okay. Prafullam, that which is blossom, adikatyayam, dhatumayam, in that which filled with minerals, dhatumayam. Okay, he saw. Now what happens? Tato mrugendrasya mrugendragami vadhaya vadhyasya sharam sharanyah jata bhishango nrupatirnishangat uddhartumaichat prasabhodhritarihi iti. Tatah, having seen that cow, what he does, he tries to get arrow and hit on that simha, but he couldn't. Why? So here it will be explained. Tatah, after that, mrigendragami sharanyah prasabhodhritarihi nrupatihi. Now these all are the adjectives of nrupati. Kidrushah nrupati uchyate mrigendragami. Mriga Indra nama simha. One who walks like a lion. Oh, okay. Mrigendragami, one who walks
like mृग simha mृगेन्द्र तत्र गजगामी simhagami mृगेन्द्रगामी. So what happens whenever they describe the beauty of woman, they say gajagami mृग अथवा हरिणी को क्या बोलते हैं, हरिण. But gajagami means one who walks very slow. That Like is an elephant, yeah. मृगगामिनी इति उच्यते. मृगेन्द्रगामी नाम one who walks like lion. Okay. Sharanyah, the protector of the distressed. Prasabhodhritari नाम one who has extirpated his enemy. Extirpated or that is the word. The by force extirpated his enemy. Nrupati, that king. Jatabhishangah nama, becoming one who has been humiliated. Abhishangah, humiliated. Parabhavah jatah, abhishangah nama parabhava iti amara. Vadhyasya, one who is worthy of be killed. Vadhyasya, now that Simha was Vadya because he has attacked that cow, right? So he was supposed to be get killed by king. So Vadyasya Mrigendrasya Vadhaya, for his Vadha Kartum, Nishangat, that Nishanga ityasya English madhye kim uchyate? Quiver. From that quiver, he just Sharam Uddhartum Aichat. He just wanted to get arrow from that quiver, but he was not able to. That will be described in next shloka. Let's see. Tatah nama, when he sees Simha darshananantaram, after looking at that Simha, Mrigendragami, one who walks like Simha, Simhagami, अथवा अत्र एवमपि कर्तुं शक्यते, सिंहं प्रति यः गच्छति तादृशः अपि अर्थं स्वीकर्तुं शक्यं. शरणं रक्षणं, शरणं गृह रक्षित्रोः इति अमरः. शरणं रक्षणे इति गृहे. शरणं रक्षणे गृहे इति यादवः. शरणम् इत्यस्य रक्षणम् इति अपि अर्थः, गृह इति अपि अर्थः. गृहं रक्षणम् एव करोति इति कृत्वा तस्य शरणम् इति नाम. शरणे साधुः नाम, रक्षणे साधुः यः भवति सः शरण्यः. तत्र साधु इति यत् प्रत्ययः, यत् प्रत्ययेन शरण्य इति शब्दं रूपं साधितं. प्रसभेन बलात्कारेण उद्धृता अरयः येन सह प्रसभोद्धृतारिः. दिलीपस्य विशेषणं. बलेन, स्वबलेन, उद्धृताः, uprooted the enemies, that kind of नृपति. राजा जाताभिषङ्गः, तस्य पराभवः जातः अधुना. कस्मात्? वस्तुतस्तस्य कर्तव्यं यत् धेनुरक्षणं तस्य कर्तव्यं, किन्तु अधुना तस्य धेनुः एव अनेन नीता, सिंहेन नीता इति कृत्वा राज्ञः पराभवः जातः. जातपराभवः इति अर्थः. वद्यस्य, वदार्हस्य, वधं कर्तुं योग्यः अधुना सिंहः. दण्डादिभ्यः यः प्रत्ययः भवति, दण्डादिभ्यो यः अनेन सूत्रेण, तेन वध्य इति रूपं साधितं. वध्य. मृगेन्द्रस्य वधाय निषङ्गात् तूर्णरात् इति अपरः शब्दः. तूर्णरात्. तूर्णोपासङ्ग तूनीर, तूनीर इति अपि शब्दः. अनिषङ्ग, इषुधिः इति द्वयोः इति अमरः. शरम् उद्धर्तुम् ऐच्छत्. He just wanted to get a arrow from that quiver. Then what happens? वामे तरस्तस्य करः प्रहर्तुः नखः प्रभाभूषितकङ्कपत्रे सक्ताङ्गुलिस्साय कपुङ्ख एव चित्रार्पितारम्भ इवावतस्थे. अधुना it appears he was just stunned, स्तब्धः जातः. सः किमपि कर्तुं न शक्तवान् इति अर्थः. तस्य अन्वयम् एवं वर्तते. प्रहर्तुः तस्य वामेतरः, वामेतरः हस्तः, दक्षिणहस्तः, करः, दक्षिणकरः. वामस्य इतरः वामेतरः करः हस्तः. नखप्रभाभूषितकङ्कपत्रे, सायकपुङ्खे
एव सक्तांगुलिः चित्रार्पितारंभ इव अवतस्थे. The meaning of this shloka is Vametarah karah means the right, other than left hasta means right hasta. Saktangulihi, sakta angulihi tasya, being one whose finger have got stuck. Saktangulihi sayakapunkhe eva in the feather part of that arrow. In that way, the feather part of the sayakapunkhe, the feather part of that arrow. Nakha prabha bhushita kankapatre, in that which is brightness prabha of the nails decorated the feather of the white kanka. Kanka ityasya kim arth? Kankastu कर्कटः. कंकः पक्षी विशेष स्यात् उक्ताकारे युधिष्ठिरे इति विश्वः. अस्य कः अर्थः? नखप्रभाभूषित कंकपत्र. कंक हीरोन इत्यस्य, व्हाइट हीरोन इत्यस्य कः अर्थः? HARON. Yeah, it's like a stork, like a crane. अच्छा अच्छा. वो जो पक्षी होता है ना, बड़े पाँव, लंबे पाँव वाला, और हाँ, बगुला. पानी में बैठ के मछली पकड़ता रहता है. बगुला, या बगुला. अच्छा. ओके. तस्य सायकपुंखे कर्तरी यस्य मूलप्रदेशे एव कर्तरी पुंखे इति यादव. हाँ. अवतस्थे means remained. He remained like that. How? Chitrarpitarambha iva, like the action arambha that was committed to a picture. Okay, now we'll see Sanjeevani Tika. Prahartuhu. I think you need, sorry Avinash ji, I think English translation में correction करना. Shaft of the arrow है. अच्छा. SHA. पिक्चर ऐसा भी आया, मैं वो ही भी करना चाहता था. कहाँ है वो? With his fingers, not its, but his fingers, or with the fingers of the right hand. Okay, its fingers stuck fast to the shaft. SHAFT. Haft लिखा है, shaft लिखना है. हाँ, कौन कहाँ? His fingers stuck fast to the haft of the arrows. Shaft. SHAFT. अच्छा, यहाँ. हाँ, sorry. Okay. And T picture, ऐसा कौन सा ट्रांसलेट? हाँ, वही the picture होगा सर. THE होगा, the picture. Yeah. Sorry. Picture. Try foods. G. Okay. Thank you. So as he wished to strike, his right hand with its fingers stuck fast to the shaft of the arrow. The heron's feathers whereof were beautifully tinted by the luster of its nails. किसके nails का luster था ये? जो नख प्रभा भूषित है, तो किसके नख? Either बगुले के होंगे, नहीं तो राजा के. अभी उंगलियां सख्त हो गई है तो शायद, पता नहीं कैसे. मैं एक हिंदी ट्रांसलेशन यदि मिलता है तो देखूंगा इसका. एकवारं तत्र एकं परं पुस्तकम् अस्ति, पश्यामि. सिंहं प्रहर्तुं तुनिराच्छरम् उद्धर्तु कामः दिलीपराजः स्वदक्षिणकरं तुनिरं प्रति अनयत्. तत् करनखकान्ति नाम तस्य एव नखस्य कान्तिः बाणमूलस्थानि कंकपत्राणि भासयन्ति स्म, as though it was